अहो बिले गारुड़ शैल मध्ये कृपावशात् कल्पित सन्निधानम् लक्ष्म्या समालिंगित वाम भागम् लक्ष्मी नृसिंहं शरणं प्रपद्ये लक्ष्मी नृसिंहं शरणं प्रपद्ये वृत्तोत्फुल्ल विशालाक्षं विपक्षक्षयदीक्षितं निनादत्रस्त विश्वाण्डं विष्णुमुग्रं नमाम्यहम् सर्वैरवध्यतां प्राप्तं सबलौघं दिते सुतं नखाग्रैश्शकलीचक्रे यस्तं वीरं नमाम्यहम् पदाविष्टब्धपातालं मूर्ध्नाविष्टत्रिविष्टपं भुजप्रविष्टाष्टदिशं महाविष्णु नमाम्यहम् ज्योतींश्यर्केन्दुनक्षत्रज्वलनादीन्यनुक्रमात् ज्वलन्ति तेजसा यस्य ज्वलन्तं तं नमाम्यहम् सर्वेन्द्रियैरपि विना सर्वं सर्वत्र सर्वदा जानाति यो नमाम्याद्यं तमहं सर्वतो मुखं नरवत्सिंहवच्चैव यस्य रूपं महात्मनः महासटं महादंष्ट्रं तं नृसिंहं नमाम्यहम् यन्नाम स्मरणाद्भीताः भूतवेतालराक्षसाः रोगाद्याश्च प्रणश्यन्ति भीषणं तं नमाम्यहम् सर्वे प्रियं समाश्रित्य सकलं भद्रमश्नुते श्रिया च भद्रया जुष्टः यस्तं भद्रं नमाम्यहम् साक्षात् स्वकाले संप्राप्तं मृत्युं शत्रुगणानपि भक्तानां
नाशयेद्यस्तम् मृत्यु मृत्यु नमाम्यहम्। नमस्कारात्मकं यस्मै विधायात्मनिवेदनं त्यक्तदुःखोऽखिलान् कामानस्नुते तं नमाम्यहम्। दासभूताः स्वतः सर्वे ह्यात्मानः परमात्मनः अतोऽहमपि ते दासः इति मत्वा नमाम्यहम्। इति श्री मंत्रराज पदस्तोत्रम् शंकरेण आदरात् प्रोक्तम् पदानां तत्त्वमव्ययम् त्रिसंध्यं यो जपेन्नित्यं विद्यायुश्रीश्च वर्धते। त्रिसंध्यं यो जपेन्नित्यं विद्यायुश्रीश्च वर्धते। ఈ స్తోత్రాన్ని విన్న వారికి పఠించిన వారికి విద్య ఆయుష్ ఐశ్వర్యము వృద్ధి పొందుతాయి।